संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में आप जानकारी प्राप्त कर रहे थे कि किम शब्द के रूपों के साथ चित्त जोड़कर कैसे प्रयोग करना। इस पाठ में भी हम उसी के बारे में और अभ्यास करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। अहो अद्य बहवः छात्राः दृश्यन्ते। केचन बालकाः सन्ति, काश्चन बालिकाः सन्ति, काश्चन मातरः अपि सन्ति। उत्तमम्। एतानि वाक्यानि परिशीलयन्तु। केचन बालकाः सन्ति, काश्चन बालिकाः सन्ति, काश्चन मातरः सन्ति। एतेषु सर्वेषु वाक्येषु चन इत्यस्य प्रयोगः कृतः अस्ति। पूर्वतनपाठे वयम् एतादृशवाक्यानाम् अभ्यासं कृतवन्तः एव। केचन जनाः, काश्चित् बालिकाः, कानिचित् फलानि इत्यादीनि वाक्यानि। चन चित् इत्येतयोः अभ्यासं वयं कृतवन्तः। यत्र अनिश्चयार्थः भासते तत्र एतयोः प्रयोगः क्रियते। यथा तत्र केचित् जनाः सन्ति। कति इति न जानामि। तादृशेषु अवसरेषु केचित् जनाः सन्ति इत्यादीनि वाक्यानि वदामः। वयम् एतेषां सर्वेषां रूपाणाम् अभ्यासं पूर्वतनपाठे कृतवन्तः। तत्र पुनः किं शब्दस्य पुल्लिङ्गरूपैः सह, स्त्रीलिङ्गरूपैः सह, नपुंसकलिङ्गरूपैः सह अपि चित् अथवा चन योजनेन कथं वाक्यानि करणीयानि इति ज्ञातवन्तः। इदानीं तद्विषये वयम् एकम् अभ्यासं कुर्मः। अत्र कानिचित् वाक्यानि लिखितानि सन्ति। वाक्यस्य आरम्भे रिक्तं स्थानम् एकम् अस्ति सर्वत्रापि। तत्र किं शब्दस्य पुल्लिङ्गरूपं तेन सह चित् इत्यस्य योजनं कृत्वा भवद्भिः पूर्णं वाक्यं वक्तव्यं। यथा कविः अस्ति, कः चित्, कश्चित् तद् रूपं भवन्तः जानन्ति। कविः अस्ति, कश्चित् कविः अस्ति, एवं वाक्यं वक्तव्यं। वदन्ति वा? अस्तु, वदामः। कविः अस्ति, कश्चित् कविः अस्ति। उत्तमं। पुनः एकवारं वदन्तु। कविः अस्ति, कश्चित् कविः अस्ति। अत्र बहुवचनरूपस्य प्रयोगः करणीयः। स्मरन्तु, वदन्तु। कवयः सन्ति, केचित् कवयः सन्ति। ग्रन्थं पठामि, कञ्चित् ग्रन्थं पठामि। ग्रन्थान् पठामि, कांश्चित् ग्रन्थान् पठामि। कांश्चित् ग्रन्थान् पठामि। समीचीनम्। बालकेन सह क्रीडामि, केनचित् बालकेन सह क्रीडामि। बालकैः सह क्रीडामि, कैश्चित् बालकैः सह क्रीडामि। जनाय धनं ददामि, कस्मैचित् जनाय धनं
जनेभ्यः धनं ददामि आपणात् फलम् आनयामि आपणेभ्यः फलम् आनयामि बन्धोः गृहं गच्छामि बन्धूनां गृहं गच्छामि विद्यालये सः पाठयति विद्यालयेषु सः पाठयति बहु समीचीनम् अत्र सर्वत्र किं शब्दस्य पुल्लिङ्गरूपैः सह चित् इत्यस्य योजनं कृत्वा वयं वाक्यानि रचितवन्तः तस्मिन्नेव स्थाने चित् इति स्थाने चन इत्यस्य योजनं कृत्वापि वाक्यानि वक्तुं शक्यन्ते यथा कश्चन कविः अस्ति केचन कवयः सन्ति एतेन क्रमेण सर्वाणि रूपाणि वक्तुं शक्यन्ते इदानीं द्वितीयम् अभ्यासं कुर्मः पूर्वतनपाठे एतदपि उक्तमस्ति यत् कश्चित् केचित् इत्यादयः शब्दाः अपि विशेषणानि भवन्ति इति यदा वयं विशेषणानाम् उपयोगं कुर्मः तदा विशेष्यस्य यत् लिङ्गम् अस्ति तदेव लिङ्गं विशेषणमपि अनुसरति इत्यपि ज्ञातवन्तः यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि इत्यपि वयं ज्ञातवन्तः अतः अत्र पुरतः यदि नपुंसकलिङ्गशब्दः भवति तर्हि किं शब्दस्यापि नपुंसकलिङ्गरूपस्य एव प्रयोगः करणीयः अत्र यानि वाक्यानि सन्ति एतेषु वाक्येषु अग्रे विशेष्यवाचकशब्दाः सर्वे नपुंसकलिङ्गाः सन्ति अतः अस्माभिः किं शब्दस्य नपुंसकलिङ्गरूपाणि उपयुज्य वाक्यानि इदानीं वक्तव्यानि वक्तुं शक्यते वा आम् शक्यते अस्तु वदामः इदानीं फलम् अस्ति किञ्चित् फलम् अस्ति वदन्तु फलम् अस्ति किञ्चित् फलम् अस्ति फलानि सन्ति कानिचित् फलानि सन्ति पुनः वदन्तु फलानि सन्ति कानिचित् फलानि सन्ति तदेव रूपद्वयम् उपयुज्य पुनः वक्तव्यं द्वितीयाविभक्तौ वदन्तु फलं खादामि किञ्चित् फलं खादामि फलानि खादामि कानिचित् फलानि खादामि मित्रेण सह क्रीडामि केनचित् मित्रेण सह क्रीडामि मित्रैः सह क्रीडामि कैश्चित् मित्रैः सह क्रीडामि मित्राय मिष्टान्नं रोचते कस्मैचित् मित्राय मिष्टान्नं रोचते कस्मैचित् संशयः नास्ति खलु पुनः वदन्तु मित्राय मिष्टान्नं रोचते कस्मैचित् मित्राय मिष्टान्नं रोचते
मित्रेभ्यः मिष्टान्नं रोचते केभ्यश्चित् मित्रेभ्यः मिष्टान्नं रोचते नगरात् सः आगतवान् कस्माच्चित् नगरात् सः आगतवान् नगरेभ्यः ते आगताः केभ्यश्चित् नगरेभ्यः ते आगताः पुस्तकस्य लेखकः सः कस्यचित् पुस्तकस्य लेखकः सः पुस्तकानां लेखकः सः केषाञ्चित् पुस्तकानां लेखकः सः वने सिंहः अस्ति कस्मिंश्चित् वने सिंहः अस्ति वनेषु हरिणाः सन्ति केषुचित् वनेषु हरिणाः सन्ति बहु समीचीनं भवती वदतु फलं खादामि पूर्णं वाक्यं वदतु किंचित फलं खादामि उत्तमं भवती वदतु मित्रैः सह क्रीडामि कैश्चित् मित्रैः सह क्रीडामि लिखिता वदतु पुस्तकस्य लेखकः सः कस्यचित् पुस्तकस्य लेखकः सः रूपा वदतु वनेषु हरिणाः सन्ति केषुचित् वनेषु हरिणाः सन्ति अहल्या वदतु नगरेभ्यः ते आगताः केभ्यश्चित् नगरेभ्यः ते आगताः बहु समीचीनम् अब आप जान ही गए होंगे कि चित्त या चन निपात के साथ किम शब्द का जब भी प्रयोग किया जाता है तब वह भी विशेषण बन जाता है। विशेषण विशेष्य के समान नियम के अनुसार विशेष्य नपुंसक लिंग में हो तो विशेषण भी उसी लिंग का होगा। एतावता पुल्लिङ्गरूपाणां नपुंसकलिङ्गरूपाणां च अभ्यासं कृतवन्तः। इदानीं स्त्रीलिङ्गरूपाणाम् अभ्यासं कुर्मः। अत्रापि तादृशानि एव वाक्यानि सन्ति। आरम्भे एकः शब्दः न लिखितः अस्ति। चित् प्रयोगं कृत्वा चित् अथवा चन इत्यस्य प्रयोगं कृत्वा पूर्णं वाक्यं भवद्भिः वक्तव्यं। वदन्ति वा? अस्तु वदामः। बालिका अस्ति काचित् बालिका अस्ति बालिकाः सन्ति काचित् बालिकाः सन्ति समस्यां वदामि काञ्चित् समस्यां वदामि समस्याः वदामि काचित् समस्याः वदामि बालिकया गीतं कयाचित् बालिकया गीतं बालिकाभिः गीतं काभिश्चित् बालिकाभिः गीतं देव्यै नमः कस्यैचित् देव्यै नमः देवीभ्यः नमः काभिश्चित् देवीभ्यः नमः नद्याः जलम् आनयतु कस्याश्चित् नद्याः जलम् आनयतु नदीभ्यः जलम् आनयतु काभ्यश्चित् नदीभ्यः जलम् आनयतु सख्याः गृहं गच्छामि कस्याश्चित् सख्याः गृहं गच्छामि कथानां लेखकः सः कासाञ्चित् कथानां लेखकः सः दुर्घटनायां सः व्रणितः कस्याञ्चित् दुर्घटनायां सः व्रणितः दुर्घटनासु ते व्रणिताः कासुचित् दुर्घटनासु ते व्रणिताः। इन वाक्यों में तो विशेषण और विशेष्य दोनों ही स्त्रीलिंग थे। इदानीम् अन्यविधम् एकम् अभ्यासं कुर्मः। अहं वाक्यम् उच्चारयामि। आरम्भे चित् युक्तः शब्दः योजनीयः। कथां कथयतु काञ्चित्
कथां कथयतु। सेवकम् आह्वयतु। कञ्चित् सेवकम् आह्वयतु। फलानि खादामि। कानिचित् फलानि खादामि। मित्रैः सह क्रीडामि। कैश्चित् मित्रैः सह क्रीडामि। नगरे निवसामि। कस्मिंश्चित् नगरे निवसामि। चित् चन इत्येतयोः निपातयोः विषये वयं सर्वमपि ज्ञातवन्तः। संतप्तायसि संस्थितस्य पयसो नामापि न श्रूयते। संतप्तायसि संस्थितस्य पयसो नामापि न श्रूयते। मुक्ताकारतया तदेव नलिनी पत्रस्थितं राजते। मुक्ताकारतया तदेव नलिनी पत्रस्थितं राजते। स्वात्या सागरशुक्तिसम्पुटगतो तज्जाते मौखिकम्। स्वात्या सागरशुक्तिसम्पुटगतं तज्जायते मौक्तिकम्। प्रायेण अधममध्यम उत्तमगुणः संसर्गतो जायते। प्रायेण अधममध्यम उत्तमगुणः संसर्गतो जायते। सुभाषितस्य अर्थः। कश्चन जलबिन्दुः कुत्र कुत्र तिष्ठति चेत् कीदृशं रूपं प्राप्नोति इति अस्मिन् सुभाषिते आरम्भे वर्णितम् अस्ति। जलबिन्दुः यदि संतप्ते अयसि तिष्ठति तर्हि सः तत्र एव विलीनः भवति। सः कुत्र गतः इत्येव न ज्ञायते। तस्य नामापि न श्रूयते। सः एव जलबिन्दुः यदि नलिनी पत्रस्य उपरि तिष्ठति तर्हि सः मुक्ता इव विराजते। सः एव जलबिन्दुः यदि स्वाति नक्षत्रे सागर शुक्ति संपुटे तिष्ठति तर्हि मौक्तिक रूपेण परिवर्तनं प्राप्नोति। एवं उक्त्वा अनन्तरं सुभाषितकारः वदति वस्तुनः उत्तमत्वम् अधमत्वं मध्यमत्वं वा संसर्गतः जायते। तत्तद् वस्तु कस्य पार्श्वे तिष्ठति तदनुसारं तस्य मूल्यं परिवर्तते। एवमेव मनुष्यः अपि कस्य सहवासे तिष्ठति तदनुसारं गुणान् प्राप्नोति।
यदि दुर्जनानां सहवासे तिष्ठति तर्हि सः अपि दुर्जनः भवति, यदि सत्पुरुषाणां सहवासे तिष्ठति तर्हि सः अपि सत्पुरुषः भवति। अतएव सहवासः अत्यन्तं प्रधानः। सत्पुरुषाणामेव सहवासः अस्माभिः करणीयः। जब अग्नि में तप्त लोहे पर जल की एक बूंद गिरती है तब उस पर जल बिंदु का अस्तित्व ही नष्ट हो जाता है, किंतु वही जल बिंदु जब कमल के पत्ते पर गिरती है तो मोती का आकार में शोभायमान होती है। वही जल बिंदु स्वाति नक्षत्र में सागर की सुक्तियों का संसर्ग पाकर मोती बन जाती है। इसलिए सुभाषितकार ने कहा है कि उत्तम, मध्यम और अधम गुण संसर्ग से ही उत्पन्न होते हैं। अभिमन्युः अर्जुनस्य पुत्रः, तस्य पत्नी उत्तरा। कदाचित् तयोः गृहं प्रति कश्चन महर्षिः आगतवान्। उत्तरा अतिथि सेवायाम् अत्यन्तं दक्षा। सा तं महर्षिं स्वागतीकृतवती, पाद्यादिकं दत्तवती, तस्य स्नानस्य व्यवस्थां कृतवती। पूजादीनाम् अनन्तरं तस्मै रुचिकरं भोजनम् अपि दत्तवती। एतेन सः महर्षिः सः गमनसमये उत्तरायै उपायनरूपेण एकं दर्पणं दत्तवान्। उक्तवान् च, वत्से, एषः साधारणः दर्पणः न, अपितु कश्चन विशिष्टः दर्पणः अस्ति। अस्य वैशिष्ट्यम् एतदस्ति, भवती यदि एतं गृहीत्वा पश्यति तर्हि अत्र तस्य मुखं दृश्यते यः सर्वदा भवतीमेव स्मरति। एवं उक्त्वा दर्पणं दत्त्वा ताम् आशिषा अनुगृह्य महर्षिः गतवान्। उत्तरा अपि अत्यन्तं सन्तुष्टा अभवत्। अनन्तरम् उत्तरा कुतूहलेन तं दर्पणं दृष्टवती। तस्याः आश्चर्यस्य सन्तोषस्य च सीमा एव न आसीत्। किमर्थम् इत्युक्ते तत्र अभिमन्योः मुखमेव दृश्यते। तन्नाम कः अर्थः? अभिमन्युः सर्वदा उत्तरां स्मरति, अतः एव तस्य मुखं तत्र दृश्यते स्म। तावता एव भगवान् श्रीकृष्णः तत्र आगतवान्। उत्तरा सन्तोषेण भगवन्तं नमस्कृतवती, दर्पणस्य विषयं च उक्तवती। श्रीकृष्णोऽपि कुतूहलेन तं दर्पणं स्वीकृत्य परिशीलितवान्। यदा तयोः मध्ये वार्तालापः प्रचलति स्म, तावता एव बहिर्गताः पाण्डवाः सर्वेपि तत्र आगतवन्तः। ते सर्वेपि उत्तरायाः मुखात् दर्पणस्य वृत्तान्तं श्रुतवन्तः। सर्वेषामपि आश्चर्यं जातं, महत् कौतूहलं च जातं। तर्हि एतस्य दर्पणस्य परीक्षा करणीया इति ते सर्वेपि चिन्तनं कृतवन्तः। तदा युधिष्ठिरः श्रीकृष्णम् उक्तवान्, भगवन्, भवानेव एतस्य दर्पणस्य परीक्षां करोतु इति। श्रीकृष्णः दर्पणं गृहीतवान्। पाण्डवेषु एकैकः अपि चिन्तयति, अहं कृष्णभक्तः, अहं सर्वदा कृष्णमेव स्मरामि, अतः मम मुखमेव तत्र दृश्यते इति। परन्तु अहो आश्चर्यं, तेषु कस्यापि मुखं तत्र न दृश्यते, परन्तु तत्र दृश्यते दुष्टस्य शकुनेः मुखम्। तत् दृष्टवतां तेषां सर्वेषाम् आश्चर्यं जातं, निराशा अपि जाता। तदा तेषां शङ्कायाः समाधानं कुर्वन् कृष्णः उक्तवान्, अहं तु सर्वदापि भवतां पार्श्वे एव भवामि एव,
अतः पुनः पृथक् मम स्मरणस्य आवश्यकता तु न भवति। परन्तु अयं दुष्टः शकुनिः एवं न, सः सर्वदापि मम विषये चिन्तनं करोति। कृष्णः कथं मारणीयः, कथं कृष्णस्य पराजयः सम्पादनीयः इति सर्वदापि मम विषयमेव सः चिन्तयति। उद्देशः उत्तमः वा भवतु अनुत्तमः वा भवतु, सः सर्वदा मामेव स्मरति इति तु सत्यम्। अतः एव अत्र तस्य मुखं दृश्यते इति। भगवतः वचनं श्रुत्वा तेषां सर्वेषामपि समाधानं जातम्। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ ये पार्ट अब यहीं समाप्त होता है। अगले पार्ट में आपसे फिर भेंट होगी। तब तक के लिए धन्यवाद। Thank you.